स्वदर्दधातो बृहद्स्वामरुतः श्रीमानः सुभज्ञामानो विदधे सुजमयः यज्ञजुह्वामनवः सूरजग्रधो विश्वेनो देवाय वसागमन्यः भद्रं कर्णेभिः देवा भद्रं पश्येमाघविजयजराः श्रीरैरङ्गैर्वागुधसनो भृजसे महिदेवहिताञ्जनायोः सतमेनो धरदो यादुर्देवा चित्रानशकराचरधन्तनो नम पुत्राधो चित्रवितरो भवन्ति मानो मध्याधीनिघटायुर्वन्दो आदित्यौरदितिरान्तर्भ्यमदिजन्मादा सपिता सपुत्रः विश्वदेवाय दितेः पञ्चजना आदित्यजातमदित्यजनित्वन्मायोः शान्तिरान्तर्गतो शान्तिः पृथिवी शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वदेवाः शान्तिर्ब्रह्म शान्तिः सर्वको शान्तिः शान्तिरेव शान्तिः सामा शान्तिरधिजतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। छोरी बायात नक्षत्र छोरी श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी